नाम मधु याते रुद्र शिवा तनु शिवा विश्वाह भेषजी शिवा रुद्रस्य भेषजी तया नम्र जीवसे हिमागं रुद्राय तपसे कवर्तिने क्षयद्वीराय प्रभरामहे मतिं यथा नश्यमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातरं मृणानो रुद्रोतनोमयः कृते क्षयद्वीराय नमसा विधेमते यच्छञ्चयोष्टमनुरायजे पिता ततश्यामतवरुद्रप्रणेदौ मानो महान्तमतमानोर्भगं मानो क्षन्तमतमानोक्षितं मानोवधेः पितरं मोदमातरं प्रियामानस्तनुवरुद्ररीरिषः मानस्तोकेतन ये मानायुषिमानो गोषिमानो अश्वेषुरीरिषः वीरान्मानो रुद्रभामितोपधीर्हविष्मन्तो नमसा विधेमते आरात्ते गोघ्नोत पुरुषज्ञे क्षयद्वीराय सुमनमस्मेते अस्तु रक्षा च नोधि च देव ब्रूह्यथा च न शर्म यच्छद्विपुरः स्तुहि श्रुतङ्गर्तसदैवान् मृगन्न भीममुपहत्नमुग्रं मृडाजरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निव बन्धुसेनाः परिणो रुद्रस्य हेतृप्रणक्ति परित्वेषस्य धर्मतरघायोः अवस्थिरामघवद्भ्यस्तनुष्वमेध्वस्तोकायतनयाय मृडया मीठुष्टमशिपदमशिपुहनः सुमना भव रमे वृक्षाय धन्निधाय कृत्तिं वसानाचर पिनाकं बिभ्रदागहि विकीर्दविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगुं हेतयोऽन्यमस्मन्निव बन्धुताः सहस्राणि सहस्रधा बाहुवोस्तव हेतयः तासामीशानो भगवः पराचीनामुखाकृति सहस्राणि सहस्रशो ये रुद्रादिभूम्यां तेषागं सहस्रयोजनेव धन्वा तन्मसि अस्मिन्महत्यर्नवेऽन्तरिक्षे भवाधि नीलग्रीवाशितिकण्ठा शर्वाधाक्षमाचराः नीलग्रीवाशितिकण्ठादिवकं रुद्रापश्रुताः हे वृक्षेषु सस्मिञ्जरा नीलग्रीवा विलोहिताः हे भूतानामधिपतयो शिखासः कवर्दिनः ये अन्येषु विविध्यन्ति पात्रेषु विपदो जनानो हे पथाम्बधिरक्षयायैलबृदा युव्युधः हे ते अर्धानि प्रचरन्ति सृकावन्तो निषङ्गिनः य एतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्थिरे तेषागुं सहस्रयोजने वधन्वा जन्मसि हिमो रुद्रेभ्यो ये पृथिव्यायेऽन्तरिक्षे ये दिव्ये शामन्नम्बादो वर्षमिषमस्तेभ्यो दश प्राचेर्दश दक्षिणा दश प्रतीचेर्दशोऽधीचेर्दशोऽर्धास्तेभ्यो नमस्ते न मृडयन्तु ते यन्ति स्मो यश्च नोद्वेष्टितं वोजं भेर्धामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् यो रुद्र अग्नौ यो अप्सयो ओषधीषु यो रुद्र विश्वाभुवना विवेश तस्मै रुद्राय नमोऽस्तु एते सहस्रमयितं भाषा मृत्याय हन्तवे तान् यज्ञस्य मायया सर्वानव यजामहे मृत्यवे स्वाहा प्राणानां ग्रन्थिरसरुद्रामा विशान्तकः तेनान्नेनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदाशिवोम् सभ्यं दत्तां वरुणश्च मन्युः व्यन्धधानहृदयेषु शत्रवः पराजितासो अपनिलयन्तां धन्वनागा धन्वनाजिञ्जयेम धन्वना तीव्राः समदोजयेम धनुष्यत्रोरपकामं कृणोति धन्वना सर्वाः दिशो जयेम शान्ता पृथिवी शिवमन्तरिक्षं द्यौर्नो देव्यभयन्नोऽस्तु शिवादिशः प्रदिशो दिशो नापो विश्वतः परिमान्तु सर्वतः शान्तिः शान्तिः शान्तिः
గంటకి ఇవ్వరా ఏభ్యో రఘోరేభ్యో ఘోరఘోరకరేభ్యः సర్వేభ్యः సర్వసర్వేభ్యో నమస్తే రుద్రరూపేభ్యः ఇందాదింద విరాజింత వీరేర్యాజనో గృహే లక్ష్మీరాస్తయాం చేతయామాసవం భృజామసి నిత్యమంగళాని భవంతు.